अथ द्वात्रिंशोऽध्यायः श्रीशुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसा तासामाविरभुच्छौरिः स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वे साक्षान्मन्मथमन्मथः तं विलोक्यागतं प्रैष्ठं प्रीत्युत्फुल्लत्रिशोबलाः उत्तस्थुर्युगपतसर्वास्तन्वः प्राणमिवागतम् काचित्कराम्बुजं शौरैर्जगृहेऽञ्जलिना मुदा काचित्तधार तद्वाहुन् मनसे चन्दनरोषितम् काचित्तञ्जलिना गृह्ण तन्वीताम्बूलचर्वितम् एका तदङ्घ्रिकमलं सन्तप्तास्तनयोरधात् एकाभ्रिकुटिमाबध्य प्रेमसन्द्रम्भविह्वला घ्नती वैक्षत्कटाक्षेपहे सन्दश्च दशनच्छदा अपरा निमिषतृग्भ्यां जुषाणा तन्मुखाम्बुजम् आपीतमपि नातृप्यत् सन्तश्चरणं यथा तं काचिन्नेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्ग्युपगृह्यास्ते योगी वानन्दसंप्लुता सर्वास्तः केशवालोक परमोत्सवनिर्वृता जुहुर्विरहजं तापं प्राज्ञं प्राप्य यथा जना ताभिर्विधूतशोकाभिर्भगवानच्युतो वृतः व्यरोचदाधिकं तात पुरुषः शक्तिभिर्यथा तः समादाय कालिन्द्या निर्विश्य पुलिनं विभुः विकसत्कुन्दमन्दार सुरभ्य निलषट्पदम् शरच्चन्द्रासु सन्दोह ध्वस्तदोषातमः शिवम् कृष्णाया हस्ततरला चितकोमलवालुकम् तद्दर्शनाह्लादविधूतहृद्रुज मनोरथान्तं श्रुतयो यथा ययुः श्वेरुत्तरीये कुचकुङ्कुमाङ्किते रचिक्लिपन्नासनमात्मबन्धवे तत्रोपवेष्टो भगवान् स ईश्वरो योगेश्वरान्तरहृदि कल्पितासन चकासगोपी परिसद्गतोऽर्चि ते लोक्यलक्ष्मेकपदं वपुर्दधत् सभाजयित्वा तमनङ्गदीपनं सहासलीले क्षणविभ्रमभ्रुवा संस्पर्शनेनाङ्ककृताङ्घ्रिहस्तयो संस्तुत्य ईषत्कुपिता बभाषिरे गोप्य ऊचुः भजन्तो नु भजन्त्येक एक एतद्विपर्ययम् नो भयाश्च भजन्त्येक एतन्नो ब्रूहि साधु भो श्रीभगवानुवाच मिथो भजन्ति ये सख्यः स्वार्थैकान्तोद्यमाहिते न तत्र सौहृदं धर्मः स्वार्थार्थं तद्धि नान्यथा भजन्त्यभजतो ये वै करुणः पितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमा भजतोऽपि न वै केचित् भजन्त्यभजतः कुतः आत्मा रामा ह्याप्तकामा अकृतज्ञा गुरुद्रुहः
नाहं तु सख्यो भजतो पिजन्तुन् भजाम्यमीशा मनुवृत्ति वृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थो झितलोकवेद स्वानं हिवो मय्यनुवृत्तये बला मया परोक्षं भजता तिरोहितं मा सूयितुं मार्हथ तत्प्रियं प्रिया न पारयेऽहं निरपद्य संयुजां स्वसाधुकृत्यं विबुधायुषापिव या मा भजन् दुर्जरगेह शृङ्खलाः संवृश्च तद्वः प्रतियातु साधुना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीसान्त्वनं नाम द्वात्रिंशोऽध्यायः अथ त्रयस्त्रिंशोऽध्यायः श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलाः जहुर्विरहजं तापं तदङ्गोपचिताशिषः तत्रारवद्गोविन्दो रासक्रीडामनुव्रतेः स्त्रीरत्नैरन्वितः प्रीतेरन्योन्यापद्मबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपे मण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यं मन्येरन्नभस्तावत् विमानशतशङ्कुलं दिवौकसां सदाराणम् औत्सुक्या प्रहितात्मनां ततो दुन्दुभयो नेदुर्निपेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः शस्त्रीकास्तद्यशोमलं वलयानां नुपूराणां किङ्किणीनां च योषितां सप्रियाणामभूच्छब्द स्तुमूलो रासमण्डले तत्रातेषु शुभेताभिर्भगवान् देवकीसुतः मध्ये मणीनां हेमानां महामरकतो यथा पादन्याशैर्भुजविधुतिभिः सस्मितैर्ध्रुविलाशैर्भजन् मध्येश्चलत् कुचपटैः कुण्डलैर्गण्डलोलैः स्विद्यन्मुख्यः कबरशनाग्रन्थयः कृष्णवध्वजो गायस्त्यस्तं तडित इवता मेघचक्रे विरेजुः उच्चैर्जगुरनित्यमाना रक्तकण्ठोरतिप्रिया कृष्णाभिरमर्षमुदिता यद्गीतेनेदमावृतम् काचित् समं मुकुन्देन स्वरजातिरमिश्रिताः उन्निन्ये पूजिता तेन प्रीयता साधु साध्वती तदेव ध्रुवमुन्निन्ये तस्यै मानं च बह्वदात् काचित्रासपरिश्रान्ता परश्वस्थस्य गदाभृतः जग्राह बाहुना स्कन्धं स्लथत्वलयमल्लिका तत्रैकांशगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाघ्राय हृष्टरोमाचुचुम्बः कस्याचिन्नाट्यविक्षिप्त कुण्डलित्विषमण्डितम्।